वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहमस्मि। अद्य पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायाम् इति सूत्रमधिकृत्य मया अध्याप्यते। अस्मिन् पाठे ये मुख्याः अंशाः वर्तन्ते तान् अधिकृत्य भवतां सौकर्याय संग्रहेण वदामि। प्रथमतः सिद्धान्तकौमुदीरीत्या सूत्रस्य अर्थः वर्ण्यते। अनन्तरं महाभाष्ये इदं वार्तिकं प्रवृत्तं वर्तते अवरादीनां पुनः सूत्रपाठे ग्रहणानर्धक्यं गणे पठितत्वात् इति। तद्वार्तिकम् अधिकृत्य मया सूत्रपाठ विवरणसन्दर्भे विव्रियते। पूर्वादीनि नव इत्येव सूत्रयितुं शक्यते। अर्थनिर्देशः पाठविशेषणार्थम् इति तत्र उच्यते। एवञ्च सूत्रपाठे पूर्वादीनां ग्रहणम् अनर्थकम्। तानि हि पूर्वादीनि इमान्यवरादीनि। इदं तर्हि प्रयोजनं द्व्यादि पर्युदासेन पर्युदासो मा भूत् इति। तच्च निराक्रियते। इदं तर्हि प्रयोजनं जसि विभाषां वक्ष्यामि इति। गणपाठे अर्धनिर्देशस्य नित्यसंज्ञा विधान एव उपयुक्तत्वात् पाठविशेषणे प्रमाणं नास्ति इति। एते विषयाः मुख्याः अंशाः वर्तन्ते अस्मिन् पाठे। इदानीम् अस्य पाठस्य संग्रहेण उपोद्घातः मया उच्यते। पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायाम् इति। इदम् अष्टाध्यायी पाठे पठितं सूत्रं। भवद्भिः इदं ज्ञातव्यम्। एतादृशं सूत्रं गणपाठेपि वर्तते। सर्वादीनि सर्वनामानि इति सूत्रविवरणकाले सिद्धान्तकौमुद्याम् एतादृशमेव पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायाम् इति सूत्रं वर्तते। तच्च सूत्रं गणपाठगतम् इति भवद्भिः अवश्यं ज्ञातव्यम्। इदानीम् अस्माभिः यत् पाठ्यते सूत्रं तत् सूत्रपाठगतम् इति अस्माभिः मनसि ध्यातव्यम्। एवञ्च पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् इति सूत्रस्य पदच्छेदः। गणपाठ पठितेन पूर्वपरावरेत्यादि सूत्रेण सर्वत्र विभक्तौ नित्यं सर्वनामसंज्ञा पूर्वादीनां प्राप्ता। सा च सर्वनामसंज्ञा अनेन अष्टाध्यायी पठितेन
पूर्वपरावरेत्यादि सूत्रेण जसि विकल्पेन विधीयते। अतः पूर्वे पूर्वाः इति रूपद्वयं भवति। सर्वनामसंज्ञायां जशसि इति सूत्रेण शीभावः पूर्वे इति, सर्वनामसंज्ञायाः अभावे रामाः इतिवत् पूर्वाः इत्यपि रूपं भवति। इदानीं महाभाष्ये इदं वार्तिकं प्रवृत्तं वर्तते। अवरादीनां पुनः सूत्रपाठे ग्रहणानर्थक्यं गणे पठितत्वात् इति। अयि भोः, गणे पूर्वपरावरेत्यादि सूत्रं पठितम्, एवं अंतरं बहिर्योगोपसंयानयोः इति सूत्रं पठितं, स्वमज्ञातिधनाख्यायामिति सूत्रं पठितम्। इदानीं किमुच्यते, तत्र पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायाम् इति रीत्या किमर्थं सूत्रं पठनीयम्? अवरादीनाम् इत्युक्तौ पूर्वादीनाम् इत्यर्थः। पूर्वादीनां पुनः सूत्रपाठे ग्रहणम् अनर्थकम्। कुतः? गणे पठितत्वात् इति। अर्थात् किमागतं? पूर्वादीनि न वा इत्येव सूत्रयितुं शक्यते इति। तत्र व्यवस्थायाम् असंज्ञायाम् इत्यादि मास्तु इति। तत्र अर्थनिर्देशः पाठविशेषेण इति तत्र एकं वारं स्टाप्। इदमुच्यते, गणे एव व्यवस्थायाम् असंज्ञायाम् इत्यादि रीत्या अर्थनिर्देशः पाठविशेषेण भविष्यति। अर्थात् तस्मिन्नेव अर्थे इत्येवमर्थः सिद्ध्यति। एवञ्च सूत्रपाठे पूर्वादीनां ग्रहणम् अनर्थकम् इत्यागतम्। अत्र गणपाठ एव पूर्वः, सूत्रपाठ एव अनन्तरकालिकः इति कथं ज्ञायते इत्युक्तौ भाष्ये इदमुक्तं, तानि हि पूर्वादीनि इमान्यवरादीनि इत्युक्तं। गणपाठ एव पूर्वः, सूत्रपाठ एव अनन्तरकालिकः इति भाष्ये उक्तम्। एवञ्च अवरादीनां सूत्रपाठे ग्रहणम् अनर्थकमित्यागतम्। इदं तर्हि प्रयोजनं द्व्यादिपर्युदासेन पर्युदासो मा भूत् इति तत्र भाष्ये उक्तं। तत्र द्व्यादिभ्यः तस्लादिप्रतिषेधः उच्यते। सः प्रतिषेधः पूर्वादिभ्यः मा भूत् इत्येवमर्थं। तत्र पूर्वादीनां सूत्रपाठे ग्रहणम् इति समाधानम् एकं वर्तते, परन्तु तदपि निराकृतं। तत्र पूर्वत्र उत्तरत्र इत्यादि प्रयोगादेव पूर्वादिभ्यः तस्लादिप्रतिषेधः न भवति इति ज्ञायते, तस्लादयः भवन्ति इति ज्ञायते। अन्ते प्रयोजनमुक्तम्। इदं तर्हि प्रयोजनं जसि विभाषां वक्ष्यामि इति तत्र महाभाष्ये उक्तम्। तत्र गणपाठे पूर्वपरावरेत्यादि गणपाठे व्यवस्थायामसंज्ञायाम् इति योऽयम् अर्थनिर्देशः वर्तते, तस्य अर्थनिर्देशस्य नित्य सर्वनामसंज्ञा विधान एव उपयुक्तत्वात् पाठ विशेषणे प्रमाणं नास्ति। तस्य अर्थनिर्देशस्य पाठविशेषणे किं प्रमाणम्? अतः पूर्वपरावरेत्यादि
अनेन अष्टाध्यायी पठितेन सूत्रेण जसि या सर्वनामसंज्ञा विकल्पेन विधीयते सा सर्वनामसंज्ञा व्यवस्थायाम् असंज्ञायाम् इत्येतस्मिन् अर्थे भवति इति न लभ्यते। अतः तल्लाभार्थं पूर्वादीनां सूत्रपाठे ग्रहणम् अवश्यं कर्तव्यम्। अर्थात् पूर्वपरावरे इत्यादि संपूर्णं सूत्रमेव पठनीयम् इति। पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् इति अष्टाध्यायी पठितं सूत्रम्। पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् इति पदच्छेदः। सर्वादीनि सर्वनामानि इति सूत्रात् सर्वनामानि इति पदम् अनुवर्तते। विभाषा जसि इति सूत्रम् अनुवर्तते। एवञ्च पूर्वादीनां व्यवस्थायाम् असंज्ञायां सर्वनामसंज्ञा गणपाठात् सर्वत्र या प्राप्ता सा जसि वा स्यात् इति अस्य सूत्रस्य अर्थः। पूर्वे पूर्वाः इत्याद्युदाहरणम्। पूर्वशब्दात् जस् प्रत्यये पूर्वात् जस् इति स्थिते अत्र पूर्वपरावरेत्यादि गणसूत्रेण नित्यं सर्वनामसंज्ञा प्राप्ता, परन्तु अनेन अष्टाध्यायी पठितेन सूत्रेण विकल्पेन सर्वनामसंज्ञायां जशस्सी इति सूत्रेण शी आदेशे पूर्वे इति रूपं भवति। सर्वनामसंज्ञायाः अभावपक्षे जशस्सी इति सूत्रं न प्रवर्तते, किन्तु प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे पूर्वाः इति रूपं भवति। इदं भवद्भिः मनसि अवश्यं स्थापनीयम्। पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायाम् इति सर्वादिगणान्तर्गतम् एकं गणसूत्रं वर्तते। एवं पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायाम् इत्येव अष्टाध्यायी पाठ पठितं सूत्रञ्च वर्तते इति भवद्भिः मनसि स्थापनीयम्। कुतः इत्युक्तौ अस्य विषयस्य उपरि कश्चन विचारः अनन्तरमेव आगच्छति। इदानीं व्यवस्था इत्यस्य अर्थः मया उच्यते। स्वाभिधानापेक्षावधिनियमो व्यवस्था इति। एवञ्च व्यवस्थायाम् असंज्ञायाञ्च इदं सूत्रं प्रवर्तते। व्यवस्थायां किं दक्षिणाः घातकाः कुशलाः इत्यर्थः। तत्र व्यवस्थायाः अगम्यमानत्वात् इदं सूत्रं न प्रवर्तते। अत्र दक्षिणशब्दः नावध्यपेक्षः। असंज्ञायां किम् उत्तराः कुरवः इति। अत्र उत्तरशब्दस्य संज्ञावाचकत्वेन इदं सूत्रं न प्रवर्तते, अतः उत्तरे इति रूपं न भवति। महाभाष्ये अवरादीनाञ्च पुनः सूत्रपाठे ग्रहणानर्धक्यं गणे पठितत्वात् इति प्रथमतः वार्तिकम् आरब्धम्। पूर्वपरावरेत्यादि सूत्रपाठे किमर्थं प्रतिपदं पूर्वादीनि जसि विभाषार्थं पठितानि, अर्थात् पूर्वादीनि नव इत्येव सूत्रयितुं शक्यते। तत्र पाणिनिमहर्षिणा अष्टाध्याय्यां सूत्रत्रयम् आरचितम्। पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायाम् इत्येकं सूत्रं, स्वमज्ञातिधनाख्यायाम् इति अपरं सूत्रम्, अन्तरं
बहिर्योगोपसंयानयोः इति अपरञ्च सूत्रम्। इदानीम् एतादृशमेव सूत्रत्रयं गणपाठे पठितमपि वर्तते। भवतु तत्र गणपाठे पूर्वादीनां स्वशब्दस्य अन्तरशब्दस्य च तत्तदर्थविशेषे सर्वत्र विभक्तौ सर्वनामसंज्ञा विहिता। अनेन अष्टाध्यायी पाठपठितेन सूत्रत्रयेण जसि विकल्पेन सर्वनामसंज्ञा विधीयते। अयं विशेषः अस्ति गणपाठपठितसूत्रस्य अष्टाध्यायी पाठपठितसूत्रस्य च। तथापि एतस्य सूत्रत्रयस्य स्थाने पूर्वादीनि नव इत्येव सूत्रयितुं शक्यते। कथमित्युक्तौ इदानीमेव मया उक्तं सर्वाद्यन्तरगणसूत्रं पूर्वपरावरेत्यादि इति। तस्मिन्नेव गणे पूर्वादीनि अर्थविशेषेण विशिष्टानि नित्यं सर्वनामसंज्ञार्थं पठ्यन्ते। एवञ्च अर्थविशेषः लब्धः तस्मिन्नेव अर्थविशेषे तेषामेव पूर्वादीनां जसि विभाषा सर्वनामसंज्ञाकार्यार्थं भविष्यति। एवञ्च लाघवात् सूत्रत्रयस्थाने पूर्वादीनि नव इत्येव सूत्रयितुं शक्यते इति पूर्वपक्षः वर्तते। इदानीं किमागतं पूर्वपरावरेत्यादि सूत्रत्रयस्थाने पूर्वादीनि नव इत्येव सूत्रं पठितव्यम् इति आशंका आगता किल। गणसूत्रे सर्वत्र विभक्तौ नित्यं सर्वनामसंज्ञा प्राप्ता। एवञ्च जसि विभक्तावपि नित्यं सर्वनामसंज्ञा प्राप्ता। तस्याञ्च प्राप्तौ पूर्वादीनि नव इत्येव जसि प्राप्तविभाषा भवति। तेषामेव गणसूत्रपठितानां पूर्वादीनाम् अत्र प्रत्यभिज्ञानं भवति। अतः व्यवस्थायाम् असंज्ञायामिति अर्धविशेषलाभोऽपि सूत्रपाठे सिद्ध्यत्येव। गणे यः अर्धनिर्देशः सः पाठविशेषेण भविष्यति। किमर्थम् एते विषयाः मया प्रस्तुताः इत्युक्तौ अयि भोः इदं पश्यन्तु, अष्टाध्याय्यां पठितानि सूत्राणि पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायां स्वम् अज्ञातिधनाख्यायाम् एवम् अन्तरं बहिर्योगोपसंयानयोः इत्येवं रीत्या वर्तन्ते। इदानीं सूत्रत्रयस्थाने पूर्वादीनि नव इति पठ्यते किल। अस्माकं सर्वेषामपि अयं सन्देहः भवति, अयि भोः व्यवस्थायामसंज्ञायाम् इत्यादयः अर्धविशेषाः कथं सिद्ध्यन्ति इति। अत एव महाभाष्ये इदं समाधानमुक्तं। गणे यः अर्थनिर्देशः व्यवस्थायामसंज्ञायाम् इत्यादिरीत्या वर्तते सः पाठविशेषेण भविष्यति। अर्थात् सूत्रपाठेपि अर्धविशेषलाभः सिद्ध्यत्येव इति। अत्रेदम् उदाहरणं तिङो गोत्रादीनि कुत्सनाभीक्ष्ण्ययोः इति सूत्रं वर्तते। तिङन्तात् पदात् गोत्रादीनि अनुदात्तानि भवन्ति इति तत्र उक्तं। पचति गोत्रम् इति उदाहरणमपि तत्र दत्तं। तत्र कुत्सनाभीक्ष्ण्यग्रहणं गोत्रादीनां विशेषणं भवति। तयोः अर्धयोः गोत्रादीनि अनुदात्तस्वराणि भवन्ति इत्यर्थः। तत्र कुत्सनाभीक्ष्ण्यग्रहणं पाठविशेषणम् इत्युक्तत्वात्
न केवलम् अस्मिन् सूत्रे किन्तु अस्मिन् प्रकरणे यत्र गोत्रादिग्रहणं वर्तते तत्र सर्वत्रापि कुत्सनाभीक्ष्ण्यग्रहणं गोत्रादिपाठविशेषणं भवत्येव। एवमेव अत्रापि सर्वाद्यन्तरगणसूत्रे पूर्वपरावरेत्यादि सूत्रे व्यवस्थायाम् असंज्ञायाम् इति वर्तते। सः अर्थविशेषः अत्रापि सूत्रपाठेऽपि भवत्येव। एवञ्च लाघवात् सूत्रत्रयस्थाने पूर्वादीनि न वा इत्येव भवतु इति पूर्वपक्षः। महाभाष्ये वार्तिककारेण अयं पूर्वपक्षः कृतः। अवरादीनाञ्च पुनः सूत्रपाठे ग्रहणानर्धक्यं गणे पठितत्वात् इति। पूर्वपक्षस्य आशयोऽपि मया वर्णितः, अस्माभिः ज्ञातश्च, परन्तु अत्र एकः विशेषः मया वर्ण्यते। अवरादीनाञ्च इति किमर्थमुक्तं वार्तिकारेण? पूर्वादीनाञ्च पुनः सूत्रपाठे इत्यादिरीत्या वक्तव्यं किल। अवरादीनामिति किमर्थमुक्तम् इत्युक्तौ अत्र प्रदीपे उद्योते च उपपत्तिः प्रदर्शिता। सा च उपपत्तिः मया इदानीं वर्ण्यते। प्रकारार्थः आदिशब्दः तेन पूर्वपरशब्दावपि गृह्येते इति कैयटः। अवरादीनाञ्च पुनः सूत्रपाठे ग्रहणानर्धक्यं गणे पठितत्वात् इति वार्तिके अवरादीनामित्यत्र यः आदिशब्दः वर्तते सः प्रकारार्थः। प्रकारो नाम सादृश्यं। कथम् एतेषां परस्परं सादृश्यमित्युक्तौ तत्तत् कार्यवत्वेन इति कुत्रचित् व्याख्याने वर्णितञ्च। एवञ्च तत्र आदिशब्दः प्रकारार्थः इति कृत्वा आदिशब्देन पूर्वपरशब्दावपि गृह्येते। एवञ्च पूर्वपरशब्दयोरपि तेन वार्तिकेन ग्रहणं सिद्ध्यति। तत्र नागेशेन एवमुक्तं, वस्तुतः लघ्वक्षरं पूर्वम् इति सूत्रेण अथवा वार्तिकेन, अजाद्यदन्तम् इति सूत्रेण च तत्र द्वन्द्वसमासे अवरशब्दस्य पूर्वनिपातः भवति। अतः वार्तिककारेण पूर्वादीनाम् इत्यनुक्त्वा अवरादीनाञ्च इत्युक्तमिति तत्र स्वारस्यं प्रदर्शितं नागेशेन। एतावत्पर्यन्तम् अयं पूर्वपक्षः अस्माभिः ज्ञातः। अवरादीनाञ्च पुनः सूत्रपाठे ग्रहणानर्धक्यम् इति किल। अवरादीनाम् अर्थात् पूर्वादीनां सूत्रपाठे ग्रहणम् अनर्थकम् इति। इयम् आशङ्का तदानीमेव युज्यते कदा यदि गणपाठ एव पूर्वः स्यात् सूत्रपाठः अनन्तरः स्यात्। यदि पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायामिति गणपाठः पूर्वः स्यात् तर्हि तेनैव अर्थविशेषः लब्धः इति कृत्वा पूर्वादीनि न वा इत्येव सूत्रयितुं शक्यते इति भवद्भिः वक्तुं शक्यते। परन्तु सूत्रपाठ एव पूर्वः इति वक्तुमपि शक्यते, स एव पूर्वः अस्तु। तथा हि आदिशब्दः कुत्र आदिशब्दः? सर्वादीनि सर्वनामानि इत्यत्र आदिशब्दः प्रकारवाची व्यवस्थावाची च दृष्टः। सर्वादीनि सर्वनामानि इत्यत्र आदिशब्दस्य प्रकारार्थतापि सम्भवति। प्रकारो नाम सादृश्यं, सादृश्यञ्च तत्तत् कार्यवत्वेन। एवञ्च प्रकारार्थप्रदर्शनाय पश्चात् अभियुक्ताः गणान् पठन्ति।
पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् इत्यादि रीत्या गणान् पठन्ति। अतः सूत्रपाठे एवञ्च इदानीं किमागतं, सूत्रपाठ एव पूर्वः इति आगतं किल, गणपाठ एव अनन्तरकालिकः इति आगतं किल, एवञ्च पूर्वादीनि न वा इति कथं सूत्रयितुं शक्यते? एवञ्च सूत्रपाठे पूर्वादीनां ग्रहणम् आवश्यकमेव, अर्थात् पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् स्वमज्ञातिधनाख्यायाम् अन्तरं बहिर्योगोपसंव्यानयोः इत्येव वक्तव्यम् इति आगतम्। इदानीम् अस्माभिः किं पृष्टं? सूत्रपाठ एव पूर्वः अस्तु इति किल, अतः सूत्रपाठे पूर्वादीनां ग्रहणम् आवश्यकमेव इति किल अस्माभिः पृष्टं। परन्तु इदानीं समाधानम् उच्यते, सूत्रपाठे पूर्वादीनां ग्रहणम् अनर्थकमेव इति। तत्र महाभाष्ये इयं पङ्क्तिः अस्ति, तानि हि पूर्वादीनि इमान्यवरादीनि इति। गणपाठ एव पूर्वः, सूत्रपाठ एव अनन्तरः इति भाष्यकारैः उक्तम्। भाष्यवाक्यस्य अयमर्थः, तानि हि पूर्वादीनि इमान्यवरादीनि इति किल भाष्यवाक्यं। तानि अर्थात् गणपठितानि, पूर्वादीनि अर्थात् पूर्वकालाश्रयाणि, इमानि अर्थात् अष्टाध्यायी पठितानि, अवरादीनि अर्थात् अवरकालाश्रयाणि, अनन्तरकालाश्रयाणि इति। एवञ्च किमागतं, गणपाठ एव पूर्वः, सूत्रपाठ एव अनन्तरः। एवञ्च सूत्रपाठे पूर्वपरावर इत्यादि अष्टाध्यायी पठितसूत्रे पूर्वादीनां ग्रहणम् अनर्थकमेव, पूर्वादीनि न वा इत्येव सूत्रयितुं शक्यते इति। एवञ्च तत्तत् कालकृतत्वात् पूर्वादिव्यवहारः इति सिद्धम्। सर्वादीनि सर्वनामानि इत्यत्र आदिशब्दः न प्रकारवाची। इतः प्राक् एवम् उक्तं किल, आदिशब्दः प्रकारवाची भवतु इति, व्यवस्थावाची मास्तु प्रकारवाची एव अस्तु इति। परन्तु तथा नैव वक्तव्यं। तथा सति अर्थात् आदिशब्दस्य प्रकारवाचित्वे कृत्स्नादिशब्दानामपि सर्वनामसंज्ञापत्तिः। कृत्स्नादिशब्दा अपि सर्वादिसमा एव। तादृश सर्वादिशब्दैः यः अर्थः प्रतिपाद्यते सोऽप्यर्थः कृत्स्नादिशब्दैरपि प्रतिपाद्यते। अतः तेषामपि सर्वनामसंज्ञा स्यात्, या च अनिष्टा। अतः तस्मिन् सूत्रे सर्वादीनि सर्वनामानि इति सूत्रे आदिशब्दः व्यवस्थावाची इत्येव वक्तव्यम्। एवञ्च सर्वादीनि सर्वनामानि इति सूत्रे सर्वादीनि इति व्यवहारादेव गणपाठस्य पूर्वत्वं निश्चीयते। एवञ्च सूत्रपाठे पूर्वादीनां ग्रहणम् अनर्थकमेव इति आगतम्। इदानीं गणपाठस्य पूर्वत्वे काचन आशंका क्रियते। गणपाठ एव पूर्वः, सूत्रपाठ एव अनन्तरः इति किल एतावत्पर्यन्तं समर्थितं। परन्तु गणपठितानां पूर्वत्वे विनिगमनं नास्ति। हेत्वभिधानमन्तरेण अयमर्थः प्रतिपत्तुम् अशक्यः। कश्चन हेतुः यदि उच्यते तर्हि निश्चेतुं शक्यते। गणपाठः पूर्वः, सूत्रपाठः अनन्तरः इति। कः हेतुः अत्र? अतः हेतोः अभिधानं नास्ति इति कृत्वा गणपाठ एव पूर्वः इति निश्चेतुम् अशक्यम्। अतः अष्टाध्यायी पठितान्येव पूर्वादीनि पूर्वकालाश्रयाणि इत्यपि वक्तुं शक्यते।
अतः सर्वादीनि सर्वनामानि इत्यत्र आदिशब्दः प्रकारवाच्येव भवतु। तत्तत् कार्यवत्वेन च सादृश्यमुच्यते। तर्हि इदानीमेव आशंका कृता कृत्स्नादिशब्दानामपि सर्वनामसंज्ञा स्यादिति। कृत्स्नादौ अतिप्रसंगस्तु अनभिधानान्न इति समाधानम्। तत्र सर्वनामसंज्ञा प्रयुक्तकार्यैः कृत्स्नादिशब्दानाम् अभिधानं नास्ति। अतः अनभिधानादेव सर्वनामसंज्ञा न भवति इति ज्ञायते। एवञ्च सूत्रपाठ एव पूर्वं भवतु इत्यपि आगतम्। एवञ्च सूत्रपाठे पूर्वादीनां ग्रहणम् आवश्यकमेव किल। पूर्वादीनि न वा इति कथं सूत्रयितुं शक्यते इति एका आशंका आगता। इदानीं समाधानमुच्यते। गणपाठ एव पूर्वः, सूत्रपाठ एव अनन्तरः। सूत्रपाठे पूर्वादीनां ग्रहणम् अनर्थकमेव। पूर्वादीनि न वा इत्येव सूत्रयितुं शक्यते। गणपाठ एव पूर्वः इति कथं ज्ञायते इति किल भवतां प्रश्नः। इदं समाधानं। पूर्वादिभ्यो नवभ्यो वा इति सूत्रे पाणिनिमहर्षिणा नवग्रहणं कृतं। नवग्रहणमेव ज्ञापकम्। यदि च नियतसन्निवेशः गणपाठः पूर्वः स्यात् तदानीं त्यदादीनाम् अधिकानां व्यवच्छेदाय नवग्रहणं सार्थकं भवति। यदि गणपाठः नियतसन्निवेशः पूर्वं न स्यात् तर्हि नवग्रहणं कम् अर्थं वदेत्। अतः पूर्वादिभ्यो नवभ्यो वा इति सूत्रे नवग्रहणमेव गणपाठ एव पूर्वः इत्यस्मिन्नर्थे ज्ञापकम्। एवञ्च सूत्रपाठे पूर्वादीनां ग्रहणम् अनर्थकमेव इत्यागतम्। ननु गणपाठस्य पूर्वत्वेपि सूत्रपाठे पूर्वादीनां ग्रहणम् आवश्यकमेव। अत्रेदं भाष्यम्। इदं तर्हि प्रयोजनं व्यवस्थायामसंज्ञायामिति वक्ष्यामि इति। प्रतिनियतविशेषणाभिधानाय प्रतिपदपाठः इति कैयटः। अतः सूत्रपाठे पूर्वादीनां ग्रहणम् आवश्यकम् इति। पूर्वादिसप्तकस्यैव व्यवस्थायामित्यादि अर्थः सम्बध्यते। स्वशब्दस्यैव अज्ञाति इत्याद्यर्थः अज्ञाति धनाख्यायाम् इत्यनेन योगः। अन्तरशब्दस्यैव बहिर्योगेत्यादि विशेषणं सम्बध्यते इत्येवमर्थः इति नागेशेन उक्तम्। एवञ्च गणपाठस्य पूर्वत्वेपि सूत्रपाठे पूर्वादीनां ग्रहणम् आवश्यकमेव इति पुनः काचन आशंका आगता। अत्रोच्यते। अत्रेदं भाष्यम्। एतदपि नास्ति प्रयोजनम् एवं विशिष्टान्येव एतानि पूर्वादीनि गणे पठ्यन्ते इति। पूर्वपरावरेत्यादि गणसूत्रे यः अर्थनिर्देशः सः पाठविशेषणार्थम्। एवञ्च गणसूत्रे अर्थनिर्देशः पाठविशेषणाय इत्युक्तत्वात् पूर्वपरावरेत्यादि सप्तकस्य व्यवस्थायाम् असंज्ञायामेव जसि सर्वनामसंज्ञा विकल्पेन भवति इत्याद्यर्थः लभ्यते एव। अतः तत्सिद्ध्यर्थं सूत्रपाठे पूर्वादीनां ग्रहणं नावश्यकम्। एवञ्च पूर्वादीनि न वा इत्येव सूत्रयितुं शक्यते। ननु गणपाठस्य पूर्वत्वेपि सूत्रपाठे पूर्वादीनां ग्रहणम् आवश्यकमेव इति पुनः आशंक्यते। अत्रेदं भाष्यम्। इदं तर्हि प्रयोजनं द्व्यादिपर्युदासेन पर्युदासो मा भूत् इति। अयमर्थः।
किं सर्वनाम बहुभ्यो अद्व्यादिभ्यः इति सूत्रम्। किमः सर्वनाम्नः बहुशब्दाच्चेति प्राग्दिशः अधिक्रियते। अयमत्र कश्चन विशेषः अस्ति भवद्भिः ज्ञातव्यः। सर्वादिगणे कैश्चित् त्यदादीनि पठित्वा पूर्वादीनि पठितानि। तत्र अद्व्यादिभ्यः इति यः प्रतिषेधः, भोः पश्यन्तु, द्व्यादीनां तसिलादिप्रतिषेधः इत्युक्तौ द्व्यादि अन्तर्गणे पूर्वादयः अपि आगच्छन्ति। पुनरेकवारं स्मारयामि। कैश्चित् सर्वादिगणपाठः परिवर्तितः। प्रथमतः त्यदादयः पठिताः, अनन्तरं पूर्वादयः पठिताः। एवञ्च अद्व्यादिभ्यः इति तसिलादीनां प्रतिषेधः पूर्वादीनामपि प्राप्नोति। इदानीं सः तसिलादिप्रतिषेधः मा भूत् इत्येवमर्थं सर्वनामसंज्ञया अर्थात् पूर्वपरावरेत्यादि सूत्रेण सर्वनामसंज्ञया तसिलादिः विधीयते। तेन द्व्यादिपर्युदासः बाध्यते। एवञ्च गणपाठस्य पूर्वत्वेपि सूत्रपाठे पूर्वादीनां ग्रहणात् ज्ञापकात् अयमर्थः लभ्यते इति बोध्यते। द्व्यादिपर्युदासः अत्र न भवति इति अत्रोच्यते। पूर्वादिभ्यः अद्व्यादिभ्य इति तसिलादिप्रतिषेधः मा भूत् इत्येतदर्थं पूर्वादीनां प्रतिपदपाठः इति यदुक्तं तन्न। आचार्यप्रवृत्तिः ज्ञापयति नैषां द्व्यादिपर्युदासेन पर्युदासो भवतीति। यदयं पूर्वत्रासिद्धमिति पूर्वत्र इति निपातनं करोति। तत्र त्रल् प्रत्ययः कृतः। एवं वार्तिककारेणापि जष्भावादिति चेत् उत्तरत्र इति प्रयोगः कृतः। उत्तरशब्दात् त्रल् प्रत्ययः कृतः। अतः एतैः प्रयोगैः इदं ज्ञायते पूर्वादिभ्यः तसिलादिप्रतिषेधः न भवति इति। अतः तसिलादिप्रतिषेधवारणार्थं पूर्वादीनां सर्वनामसंज्ञाविधानं नावश्यकम् इत्यागतम्। सूत्रपाठे पूर्वादिग्रहणस्य भाष्यकारोक्तं प्रयोजनम् इदानीम् उच्यते। इदं तर्हि प्रयोजनं जसि विभाषां वक्ष्यामि इति। यदि पूर्वादीनि न वा इत्येव सूत्र्यते तदा दोषः। गणपाठे अर्थात् पूर्वपरावरेत्यादि गणपाठे व्यवस्थायामसंज्ञायाम् इत्यादि अर्थनिर्देशस्य नित्य सर्वनामसंज्ञाविधान एव उपयुक्तत्वात् सः अर्थनिर्देशः पाठविशेषणं भवति इत्यत्र प्रमाणं नास्ति। एवञ्च अनेन अष्टाध्यायी पठितेन सूत्रेण जसि या वैकल्पिक सर्वनामसंज्ञा सा व्यवस्थायाम् असंज्ञायामेव भवति इत्यत्र किं प्रमाणम्? अतः पूर्वादीनि न वा इति कथं सूत्रयितुं शक्यते? तथा च पूर्वादीनां जसि अर्धान्तरे अव्यवस्थायां संज्ञायां वा सर्वनामसंज्ञा विज्ञायेत।
अतः तद्व्यावृत्त्यर्थं सूत्रपाठे पूर्वादिग्रहणम् आवश्यकमेव। इदानीं सूत्रपाठे पूर्वादिग्रहणे तदा पूर्वपरावरेत्यादि सूत्रत्रयं प्राप्तविभाषा भवति। अर्थात् पूर्वपरावरेत्यादि यत् गणसूत्रत्रयं वर्तते तेन नित्यं सर्वनामसंज्ञा प्राप्तौ, अर्थात् तेन गणसूत्रत्रयेण सर्वत्र विभक्तौ नित्यं सर्वनामसंज्ञा विहिता। अतः जस्यपि विकल्पेन अनेन अष्टाध्यायी पठितसूत्रत्रयेण विकल्पेन जसि सर्वनामसंज्ञा विधानात् प्राप्तविभाषा इयं भवितुमर्हति। भाष्ये जसि विभाषां वक्ष्यामि इत्यत्र विभाषामित्यस्य प्राप्तविभाषामित्यर्थः। भाष्ये प्रतिपदपाठसमर्थनम् एवं भावनीयं। प्रतिपदपाठञ्च अन्तरेण असंकरेण अर्थनिर्देशः अशक्यः कर्तुम् इति भाष्यकारैः प्रतिपदपाठः समर्थितः इति अस्माभिः ज्ञातव्यम्। असंकरेण अर्थनिर्देशः इत्यस्य अयमर्थः। सप्तस्वेव पूर्वादिषु व्यवस्था सम्बन्धः, स्वे अज्ञातिधनयोः सम्बन्धः, अन्तरे बहिर्योगादेः सम्बन्धः इत्येवं रूपः असंकरेण अर्थनिर्देशः प्रतिपदपाठमन्तरेण अशक्यः इति। तथा च पूर्वपरावरेत्यादि त्रीणि सूत्राणि अष्टाध्याय्यां यथा पठितानि तथैव वक्तव्यानि इति सिद्धम्।